नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतं। बोधिन्यां वायोः निरूपणं जायमानमस्ति। तस्मिन् प्रसङ्गे वायोः निष्कृष्टलक्षणं किम् अस्ति इति अत्र उक्तमस्ति। अतिव्याप्ति अव्याप्ति असम्भावानां निष्कृष्टलक्षणानि लक्ष्यता अवच्छेदकसमानाधिकरण्ये सति लक्ष्यता अवच्छेदक अवच्छिन्न प्रतियोगिता का भेद समानाधिकरण्यम् अतिव्याप्तिः। अव्याप्तिः तु लक्ष्यता अवच्छेदक समानाधिकरण अत्यन्त अभाव प्रतियोगित्वम्। असम्भवः तु लक्ष्यता अवच्छेदक व्यापकीभूत अभाव प्रतियोगित्वम् इति अत्र उक्तमस्ति। तस्मिन् विषये एव इदानीं वयं पश्यामः। तर्हि अत्र किमस्ति इति चेत् अतिव्याप्तिदोषस्य निष्कृष्टलक्षणं किम् अस्ति इति चेत् लक्ष्यता अवच्छेदकसमानाधिकरणे सति लक्ष्यता अवच्छेदक अवच्छिन्न प्रतियोगिताकभेद समानाधिकरण्यम् अतिव्याप्तिः। तर्हि अत्र सप्तम्याः प्रयोगः वर्तते। अतः लक्ष्यतावच्छेदकसमानाधिकरणत्वम् इति तत्र विशिष्टः भागः अस्ति। लक्ष्यतावच्छेदकसमानाधिकरणविशिष्टलक्ष्यतावच्छेदक अवच्छिन्न प्रतियोगिताकभेद समानाधिकरण्यम् इति अत्र निष्कृष्टलक्षणमस्ति। तत्र विवरणम् अस्ति। लक्ष्यतावच्छेदकसमानाधिकरणत्वे सति इति विशेषणभागः अस्ति। तस्य विवरणम् एवमस्ति। लक्ष्या अस्ति गौः, यस्य लक्षणं क्रियते तदेव लक्ष्यम्। अत्र स्त्रीलिङ्गे अस्ति इति कृत्वा लक्ष्या गौः लक्ष्या गौः तत्र गवी लक्ष्यता वर्तते। लक्ष्यतायाः अवच्छेदकः कश्चन असाधारणः धर्मः। सर्वासु गोषु गोत्वं वर्तते। अतः लक्ष्यतायाः अवच्छेदकधर्मः अस्ति गोत्वं। तत्र लक्ष्यता अवच्छेदकसामानाधिकरण्यं तत्र लक्ष्यता अवच्छेदक धर्मः सामानाधिकरणम् इत्युक्ते एकाधिकरणे वर्तमानत्वम् इत्युक्ते गोत्वस्य अधिकरणम् आश्रयः अस्ति गौः खलु। लक्ष्यता अवच्छेदकसमानाधिकरणत्वे सति इत्युक्ते लक्ष्यता अवच्छेदकं यत्र वर्तते गोत्वं यत्र वर्तते गोत्वं तु गवी वर्तते तत्रैव अत्र लक्षणमपि वर्तते। अतिव्याप्ति इत्यस्य शृङ्गित्वम् इति यदि तत्र गोः लक्षणम् इति वयं वदामः चेत् शृङ्गित्वं गोत्वस्य आश्रये तिष्ठति। यस्मिन् अधिकरणे गवी गोत्वं वर्तते तत्रैव शृङ्गित्वं तिष्ठति खलु। शृङ्गित्वं तिष्ठति इति एकः भागः। लक्ष्यतावच्छेदकसमानाधिकरणत्वे सति यद्यपि सर्वासु गोषु शृङ्गित्वं वर्तते तथापि तत्र द्वितीयविशिष्टभागः अस्ति लक्ष्यता अवच्छेदक अवच्छिन्न प्रतियोगिताकभेद समानाधिकरण्यं। तर्हि लक्ष्यता अवच्छेदक अवच्छिन्नः। तर्हि लक्ष्या अस्ति गौः गवी लक्ष्यता वर्तते। लक्ष्यतायाः अवच्छेदकः अस्ति गोत्वं। गोत्वेन अवच्छिन्ना तत्र गौः अत्र प्रतियोगी अस्ति इत्युक्ते यस्य अभावः तद् तस्य प्रतियोगी इति गोत्व अभावस्य प्रतियोगी अस्ति गौः। तर्हि लक्ष्यता अवच्छेदक अवच्छिन्ना प्रतियोगिता। लक्ष्यता अवच्छेदक इत्युक्ते गोत्वेन अवच्छिन्ना या प्रतियोगिता गवी वर्तते तादृशप्रतियोगितायाः अभावः कुत्र भवति इत्युक्ते यद् या गौः नास्ति तत्रैव प्रतियोगितायाः अभावः भवति। न्यायशास्त्रे यस्य भेदः प्रदर्श्यते सः प्रतियोगी इति वदामः। तर्हि विशिष्टा या गौः तस्याः भेदः कुत्र भवति, गोः भेदः कुत्र भवति इत्युक्ते गोभिन्नपदार्थे भवति, महिषादौ भवति। अतः लक्ष्यता अवच्छेदक अवच्छिन्न प्रतियोगिताकभेदः नाम महिषादिः। महिषः अजः यत्किमपि स्वीकरोतु तत्र समानाधिकरण्यं। महिषादौ समानाधिकरण्यं। तर्हि अस्माकं लक्षणं शृङ्गित्वं गोभिन्ने महिषादौ अपि समानाधिकरण्येन तिष्ठति। अतः इदं लक्षणं दुष्टं लक्षणं। लक्षणं लक्ष्यभिन्ने
महिषादौ अलक्ष्ये अपि गच्छति इति कृत्वा इदं दुष्टग्रस्तलक्षणं। यद् लक्षणं लक्ष्याधिकरणे अपि वर्तते तथा च लक्ष्यभिन्न अधिकरणे महिषादौ अपि वर्तते, तस्मिन् लक्षणे अतिव्याप्तिदोषः भवति। शृङ्गित्वम् अतिव्याप्तिदोषग्रस्तलक्षणम्। इदानीम् अव्याप्तिलक्षणस्य निष्कृष्टलक्षणं किम् अस्ति इति चेत् लक्ष्यता अवच्छेदकसमानाधिकरण अत्यन्ताभाव प्रतियोगित्वम् अव्याप्तिलक्षणं। तर्हि इदानीं दुष्टलक्षणम् अस्ति, अव्याप्तिग्रस्तलक्षणम् अस्ति नीलरूपवत्वं गोः लक्षणं। तर्हि इदानीं पुनः एवमेव लक्ष्या गौः गवी गोत्वम् इति विशिष्टः धर्मः, गवी लक्ष्यता वर्तते, तर्हि लक्ष्यतायाः अवच्छेदकः धर्मः अस्ति गोत्वं। लक्ष्यता अवच्छेदकसमानाधिकरण्यं, गोत्वस्य समानाधिकरणं सर्वाः गावः सन्ति, गोत्वं सर्वासु गोषु वर्तते, अतः तत्र अधिकरणम् अस्ति गौः। गवी अत्यन्ताभावः इत्युक्ते श्वेतगवी, अत्यन्त समानाधिकरणे गोत्वं यत्र वर्तते तत्र अत्यन्ताभावः नीलरूपं सर्वासु गोषु नास्ति। इदानीं श्वेतगवी अत्यन्ताभावः वर्तते, नीलरूपस्य अत्यन्ताभावः वर्तते। श्वेतगवी अस्माकं लक्ष्या वर्तते, तर्हि तत्र लक्षणं न घटते। तर्हि अस्माकम् अर्थात् नीलरूपस्य अत्यन्ताभावः श्वेतगवी वर्तते। तादृश अत्यन्ताभावस्य प्रतियोगी अस्ति नीलरूपवत्वम् इत्येव अस्माकं लक्षणम् अस्ति, अतः तद् लक्षणं दुष्टग्रस्तलक्षणम् अस्ति। यद् लक्षणं लक्ष्यस्य एकस्मिन् भागे वर्तते अन्यस्मिन् भागे न वर्तते, इत्युक्ते श्वेतगवी नीलरूपं नास्ति, अन्यत्र अन्यस्यां गवी नीलरूपं वर्तते, एकत्र अत्यन्ताभावः वर्तते, तत्र अव्याप्तिदोषग्रस्तम् अस्ति। असम्भवस्य निष्कृष्टलक्षणम् अस्ति लक्ष्यता अवच्छेदकव्यापकीभूताभाव प्रतियोगित्वम् असम्भवः इति। इदानीं दुष्टलक्षणम् अस्ति एकशपवत्वं गोः लक्षणम् इति। पुनः लक्ष्या गौः तत्र लक्ष्यता वर्तते, लक्ष्यतायाः अवच्छेदकः गोत्वं। तर्हि इदानीं व्यापकीभूत अभावः इत्युक्ते यत्र यत्र गोत्वं भवति तत्र तत्र एकशपवत्व अभावः अस्ति, कुत्रापि एकशपवत्वं नास्ति। तर्हि व्यापकीभूत अभावः अस्ति एकशपवत्वं। तर्हि एकशपवत्वं सर्वत्र वर्तते, एकशपवत्वस्य अभावः सर्वत्र वर्तते, यतोहि कुत्रापि गोषु एकशपवत्वं नास्ति। तर्हि गोत्वस्य व्यापकीभूत अभावः वर्तते एकशपवत्वं। तर्हि तादृशस्य व्यापकीभूत अभावस्य प्रतियोगी एकशपवत्व अभावस्य प्रतियोगी अस्ति एकशपवत्वं, तदेव तत्र लक्षणम् इति उक्तं। तर्हि सर्वत्र एकशपवत्वस्य अभावः एव वर्तते, व्यापकीभूत अभावः वर्तते, अतः इदं लक्षणं दुष्टग्रस्तलक्षणं। यद् लक्षणं लक्ष्ये कदापि कुत्रापि न सम्भवति तादृशलक्षणम् असम्भवदोषग्रस्तलक्षणम् इति। एवं तत्र निष्कृष्टलक्षणानि निरूपितानि। अस्तु, धन्यवादाः, नमस्कारः।